नमस्कारः मित्राणि, सर्वेभ्यः मकरसङ्क्रान्तिपर्वणः शुभाशयाः। अहमद्य प्रातःकाले 4:00 एव उत्थाय स्नानं कृत्वा मधुरमुद्गान्नं, कटुमुद्गान्नं, कूष्माण्डस्य व्यञ्जनं, तिन्त्रिणीगुडसारः च पक्ववती। तदनन्तरं पूजां कृत्वा देवाय एतान् सर्वान् पाकान् नारिकेलफलं, नारङ्गफलं, कदलीफलानि, इक्षुदण्डं च निवेदितवती। गुडतिलमिश्रणं नागवल्लीदलैर्युत पूगीफलताम्बूलमपि समर्पितवती। अस्माकं कर्नाटकराज्ये वयं सायङ्काले बन्धुबान्धवानां, सखीनां, प्रतिवेशिनां गृहेभ्यः गत्वा गुडतिलमिश्रणं दद्मः। अहमपि मम प्रतिवेशिनां कानिचन गृहेभ्यः गत्वा गुडतिलमिश्रणम्, इक्षुदण्डं, मङ्गलद्रव्याणि, कदलीफले च दत्त्वा आगतवती। अस्मिन् समये किमर्थं गुडतिलमिश्रणं खादितव्यमिति श्वः ज्ञास्यामः। नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।